ओ गण गणपतये नमः। एषोऽति चपलो दैत्यान् बाले विनाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम्। दैत्यानानाविधा दुष्टा साधुदेवद्रुमः खलाः। अतोऽस्य कण्ठे किंचित्यं रक्षां सम्बद्धुमर्हसि। ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम्। द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकशिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः। नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ। जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः। स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महा। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गजक्रीडो जानुजङ्घो ऊरू मङ्गलकीर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूमकेतु सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः। प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः। कौवेर्यां निधिपः पायादीशान्या विषनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत्। राक्षसासुरवेताल ग्रहभूत पिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति। ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम्। इव पुर्धनं च धान्यं च गृहं दारासुतान् सखी। सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा। कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम्। मारणोच्चाटनाकर्ष्य स्तम्भमोहन कर्मणि। सप्तवारं जपेदे तद्दनानावेकविंशतिः। तत्तत्फलमवाप्नोति साधको नात्र संशयः। 21वारं च पठेत् तावद्दिनानि यः। कारागृहगतं सत्यो राज्ञावध्यं च मोचयोत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः। स राजानं
पाशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचम् कश्यपेन सविरितम् मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरबेतालदैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खलाः अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरू मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूमकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौवेर्यां निधिपः पायादीशान्या विषनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरबेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दारासुतान् सखी सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्ष्य स्तम्भमोहन कर्मणि सप्तवारं जपेदे तद्दनानावेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः।
एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सत्यो राज्ञा वध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन सविरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरबेतालदैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खलाः अतोऽस्य कंठे किंचित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरू मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौवेर्यां निधिपः पायादीशान्या विषनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरबेताल ग्रहभूतः पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दारासुतान् सखी सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेजस्तु निर्विघ्नेन फलं लभेत् युद्धकाले
काले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्ष्य स्तम्भमोहन कर्मणि सप्तवारं जपेदे तद्दनानावेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः 21 वारं च पठेत् तावद्दिनानि यः कारागृहगतं सत्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन सविरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरबेतालदैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खलाः अतोऽस्य कंठे किंचित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूमकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौवेर्यां निधिपः पायादीशान्या विषनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरबेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दारासुतान् सखी सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु
ऊर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहन कर्मणि सप्तवारं जपेदे तद्दनानावेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः 21 वारं च पठेत्तावद्दिनानि यः कारागृहगतं सत्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन सविरितम् मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरबेतालदैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खलाः अतोऽस्य कण्ठे किंचित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकम् गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूमकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौवेर्यां निधिपः पायादीशान्या विशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरबेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति
ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दाराः सुतान् सखी सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहन कर्मणि सप्तवारं जपेदे तद्दनानावेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः 21 वारं च पठेत् तावद्दिनानि यः कारागृहगतं सत्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन सविरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरबेतालदैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बाले विनाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खलाः अतोऽस्य कण्ठे किंचित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकम् गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरू मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गज
कर्णकः कौवेर्यां निधिपः पायादीशान्या विषनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दाराः सुतान् सखी सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहन कर्मणि सप्तवारं जपेदे तद्दनानावेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः 21 वारं च पठेत् तावद्दिनानि यः कारागृहगतं सत्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन सविरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरवेतालदैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बाले विनाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्यानानाविधा दुष्टा साधुदेवद्रुमः खलाः अतोऽस्य कण्ठे किंचित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकं गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरो मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूमकेतु सदावतु आं
प्रमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौवेर्यां निधिपः पायादीशान्या विषनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेतान ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दारासुतान् सखी सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्ष पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्ष्यस्तम्भमोहन कर्मणि सप्तवारं जपेदे तद्दनानावेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः 21 वारं च पठेत् तावद्दिनानि यः कारागृहगतं सत्यो राज्ञावध्यं च मोचयोत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन सविहितम् मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरवेतालदैत्यदानवं सम्भवो एषोऽति चपलो दैत्यान् बाले विनाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खलाः अतोऽस्य कण्ठे किंचित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकम् गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरो मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदा
सदावतु क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौवेर्यां निधिपः पायादीशान्या विषनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेताल ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दारासुतान् सखी सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्ष्य स्तम्भमोहन कर्मणि सप्तवारं जपेदे तद्दनानावेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः 21 वारं च पठेत् तावद्दिनानि यः कारागृहगतं सत्यो राज्ञावध्यं च मोचयोत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन सविरितम् मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरवेतालदैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खलाः अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकम् गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा
धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गजक्रीडो जानुजङ्घो ऊरू मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः। अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत्स्थानं धूमकेतु सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः। प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः। कौवेर्यां निधिपः पायादीशान्या विषनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत्। राक्षसासुरवेतान ग्रहभूत पिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति। ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम्। इव पुर्धनं च धान्यं च गृहं दारासुतान् सखी। सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा। कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम्। मारणोच्चाटनाकर्ष्य स्तम्भमोहन कर्मणि। सप्तवारं जपेदे तद्दनानावेकविंशतिः। तत्तत्फलमवाप्नोति साधको नात्र संशयः। 21 वारं च पठेत् तावद्दिनानि यः। कारागृहगतं सत्यो राज्ञावध्यं च मोचयेत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः। स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत्। इदं गणेशकवचं कश्यपेन सविरितं। मुद्गलाय च तेनाथ माण्डव्याय महर्षये। मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम्। न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधास्य भवेत् याचित्। राक्षसासुरवेतालदैत्यदानवं सम्भवो। एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम्। दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खलाः। अतोऽस्य कण्ठे किंचित्यं रक्षां सम्बद्धुमर्हसि। ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम्। द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकशिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः। नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ। जिह्वां पातु गजक्रीडश्चुबुकम्।
गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरू मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धीश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौवेर्यां निधिपः पायादीशान्या विशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेतान ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दारासुतान् सखी सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहन कर्मणि सप्तवारं जपेदे तद्दनानावेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः 21 वारं च पठेत् तावद्दिनानि यः कारागृहगतं सत्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन सविरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् व्याचित् राक्षसासुरवेतालदैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बालेऽपि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खलाः अतोऽस्य कण्ठे किंचित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः
अतिसुन्दरकायस्तु मस्तकम् सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकम् गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत्स्थानं धूमकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौवेर्यां निधिपः पायादीशान्या विशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेतान ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दारासुतान् सखी सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहन कर्मणि सप्तवारं जपेदे तद्दनानावेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः 21 वारं च पठेत् तावद्दिनानि यः कारागृहगतं सत्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन सविरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेत् याचित् राक्षसासुरबेतालदैत्यदानव सम्भवो एषोऽति चपलो दैत्यान् बाले विनाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम् दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खलाः अतोऽस्य कण्ठे किंचित्यं रक्षां सम्बद्धुमर्हसि ध्यायेत् सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनं
वाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं सीताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्यस्त्योष्ठपल्लवौ जिह्वां पातु गजक्रीडश्चुबुकम् गिरिजासुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणौ पाशुपाणिस्तु नासिकां चिन्तितार्थदः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धौ पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महा धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो ऊरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहुपाणी आशाप्रपूरकः अङ्गुलीश्च नखान् पातु पद्महस्तोरिनाशन सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूमकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमा पुत्रो नैऋत्यां तु गणेश्वरः प्रतीचां विघ्नहर्ता व्याद्वायव्यां गजकर्णकः कौवेर्यां निधिपः पायादीशान्या विशनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेतान ग्रहभूत पिशाचतः पाशाङ्कुशधरः पातु रजः सत्त्वतमस्मिति ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् इव पुर्धनं च धान्यं च गृहं दारासुतान् सखी सर्वायुधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधी न भयं जायते तस्य यक्षरक्ष पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेद्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेद्यस्तु विजयं चाप्नुयात् ध्रुवम् मारणोच्चाटनाकर्षस्तम्भमोहन कर्मणि सप्तवारं जपेदे तद्दनानावेकविंशतिः तत्तत्फलमवाप्नोति साधको नात्र संशयः 21 वारं च पठेत् तावद्दिनानि यः कारागृहगतं सत्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन सविरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदम् न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्